ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे ॐ गुरुब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः ॐ श्री आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समोपस्थितं दैवत्यै समागम्या समागम्य द्रष्टुमभ्यागतो रणम् उपागम्या भविद्रमा मगस्त्यो भगवान् ऋषिः अगस्त्युवाच राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वनरीन्वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकपश्यमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं दैवासुरनमस्कृतं पूजयस्वं विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषा तेजस्वी रश्मिभावनः एषा देवासुरगणान् लोकान् पाति गवस्तिभिः एषा ब्रह्मच्च विष्णुच्च शिवस्कन्दप्रजापतिः महेन्द्रो दनादः यमा सोमो यपांपतिः पितरो वासवासाद्या यस्विनौ मारुतो मनुः वायुर्वह्ने प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः कगाः पूषगभस्ते सुवर्णसदृशो भानुर्हि स्वर्णरेता दिवाकरः हरित्रस्वसहस्राक्षि सप्तासप्तिमरीचिमान् तिमिरोमथान शम्भो स्पष्टमार्ताण्ड असुमान् हिरण्यगर्भाशशिरास्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्र शङ्खशिशिरनाशनः व्योमनाथा तमोभेदे रुघ्याजुसामपारङ्गः कनावृष्टेरपां मित्रो विन्ध्याविधिप्लवङ्गमः अतपि मण्डली मृत्युः पिङ्गला सर्वतापनः रवे विश्वो महातेज रक्तसर्वो भवोद्भवः नक्षत्रग्रहाताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वि द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्राये नमः ज्योतिर्गणानां पतये नमः जयाय जयभद्राय आर्यस्वाय नमो नमः जया नमो नमः सहस्रांसो आदित्याय नमो नमः नम नमो उघ्राय वीर्याय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मात्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्याय वत्ससे बाष्पते सर्वभक्षाय रौद्राय वपुषे नमः तमग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतज्ञायदेवाय ज्योतिषां पतये नमः तप्तजामि कराभाया वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजति प्रभो पायत्येषा तपत्येषा वर्षत्येषा गवस्तिभिः एषा सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एषा चैवाग्निहोत्रं च पलं चैवाग्निहोत्रीणां वेदच्चकृतवच्चैवाक्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविप्रभुः येन मपांसु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कचिन्नवस्तिदतिराघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एता त्रिगुणितं जत्वा यद्येषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वा वदिष्यसि एवामुक्ता तदागस्यो जगमच्चयतागतम् एता श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रेतो राघवः प्रयतात्मवान् आदित्यप्रेक्ष जप्त्वा तु परं हर्षमवाप्तवान् तिराचाम्या धनुराधाय वीर्यवान् रावणं प्रेक्ष्य वृष्टात्मा युद्धाय समोपागमात् सर्वयत्येन महता वदेतस्य वदे धृतो भवात् अथ रवीरवधनिरीक्षा उदितमानः परमं पौरुष्यमानः निषेचरपति संशयं विदित्वा सुरागणमज्जगतो गतो ॐ नमो नारायणाय हरिः ओम्